आज हम 9वीं कक्षा के द्वितीय पाठ के प्रश्न उत्तर के बारे में पढ़ेंगे, जिसमें देखिए सबसे पहला प्रश्न है एक पदेन उत्तर लिखत, अर्थात निम्नलिखितानां प्रश्नानाम् उत्तराणि एक पदेन दातव्यम्। अब येषु सर्वप्रथमम् अस्ति माता काम आदेशत, अर्थात माता काम आदेशम दत्तवती, अर्थात माता ने किसको आदेश दिया। देखिए यहाँ साफ लिखा हुआ है, आप लोग देख सकते हैं। एकदा माता स्थाल्याम तंडुलान निक्षिप्य पुत्रीम आदिशत, अर्थात एकदा माता तंडुलान निक्षिप्य पुत्रीम आदिशत। ये देखिए पुत्रीम अर्थात बेटी को आदेश दिया। अब बेटी थी किसकी, तो उसकी अपनी ना, तो यहाँ पे हम सीधा लिख सकते उत्तर में स्वपुत्रीम, स्वपुत्रीम। अस्तु, तत्पश्चात अस्ति स्वर्णकाकः कान अखादत्, स्वर्णकाकः कान अखादत्। अत्र पश्यतु, अत्र अस्ति पूर्वं पश्यतु, तं तण्डुलान् खादन्तं हसन्तं च विलोक्य बालिका रोदितुम् आरब्धा। तम अर्थात स्वर्णकाकम, तंडुलान खादंतम अर्थात सोने के कौवे ने क्या खाया, चावल खाया। अत्र पश्यतु, अत्र अस्ति अस्य उत्तरम, अर्थात तंडुलान। अत्र उत्तरे वयं तंडुलान लेखितुं शक्नुमः। किं भविष्यति, तंडुलान। तंडुलान लेखितुं शक्नुमः, अर्थात अस्य उत्तरं भविष्यति तंडुलान। तृतीय अस्ति प्रासादः कीदृशः वर्तते, अर्थात भवनः कीदृशः वर्तते। अत्र पश्यतु, अत्र अस्ति स्वर्णमयः प्रासादो, भवान् द्रष्टुं शक्नोति। स्वर्णमयः प्रासादः अर्थात प्रासादः कीदृशः अस्ति, स्वर्णमयः। अत्र वयं स्वर्णमयः लेखितुं शक्नुमः। अस्य उत्तरं किं भविष्यति, स्वर्णमयः। पश्यतु, स्वर्णमयः। तत्पश्चात् अस्ति गृहम् आगत्य तया का समुद्घाटिता, अर्थात गृहम् आगत्य तया अर्थात बालिकया का समुद्घाटिता, का उद्घाटनं कृता, अर्थात बालिका किम् उद्घाटितवती। पश्यतु, अस्य उत्तरम् अत्र अस्ति। गृहम् आगत्य तया अर्थात बालिकया मंजुषा समुद्घाटिता। अत्र किमस्ति, मंजुषा उद्घाटिता, अर्थात अस्य उत्तरं भविष्यति मंजुषा। यतोहि उत्तरं तु एक पदेन एव दातव्यम्, अर्थात अस्य उत्तरं भविष्यति मंजुषा। तत्पश्चात् अस्ति लोभाविष्टा बालिका कीदृशीं मंजुषां नयति, अर्थात लुब्धा बालिका या आसीत् सा कीदृशीं मंजुषां नयति। अस्य उत्तरं भवितुमर्हति यत् लोभाविष्टा बालिका कीदृशी। अत्र पश्यतु, लोभाविष्टा सा बृहत्तमा पश्यतु
लोभाभिष्टा सा बृहत्तमा मंजूषां गृहीतवती। अर्थात कीदृशी आसीत् मंजूषा? बृहत्तमा आसीत्। अर्थात अस्य उत्तरं वयं बृहत्तमा लेखितुं शक्नुमः। अर्थात अस्य उत्तरं भविष्यति किम्? बृहत्तमा। अस्तु, तत्पश्चात् अस्ति अधोलिखितानां प्रश्नानाम् उत्तराणि संस्कृत भाषया लिखत। अर्थात निम्नलिखितानां प्रश्नानाम् उत्तराणि पूर्णवाक्येन दत्तानि। सर्वप्रथमम् अस्ति निर्धनाया वृद्धाया दुहिता कीदृशी आसीत्? अर्थात जा वृद्धा निर्धना आसीत् तस्य जा पुत्री आसीत् सा कीदृशी आसीत्? अस्य उत्तरं प्रथम एव वाक्ये अस्ति, पश्यतु। तस्याः अर्थात निर्धना वृद्धाया, तस्या अर्थात निर्धना वृद्धाया एका दुहिता कीदृशी आसीत्? विनम्रा मनोहरा च आसीत्। अस्तु, अत्र भवन्तः लेखितुं शक्नुवन्ति यत् निर्धना वृद्धाया दुहिता कीदृशी स्थाने मनोहरा विनम्रा च। अर्थात निर्धना वृद्धाया दुहिता विनम्रा मनोहरा च आसीत्। अस्तु, इतः परमस्ति अर्थात कीदृशी इति स्थाने वयं मनोहरा विनम्रा च लेखितुं शक्नुमः। अर्थात तिष्ठतु एक निमेषः। पूर्णं तु एवमेव भविष्यति, केवलं कीदृशी स्थाने परिवर्तनं भविष्यति उत्तरे। अस्तु, कीदृशी स्थाने किं भविष्यति? विनम्रा मनोहरा च। अस्तु, तत्पश्चात् अस्ति बालिकया पूर्वं कीदृशः काकः न दृष्टः आसीत्। बालिकया पूर्वं कीदृशः काकः न दृष्टः आसीत्। अर्थात बालिकया तु बालिकया एवं पूर्वं कीदृशः स्थाने भविष्यति? पश्यतु अत्र स्वर्णपक्षः रजतचञ्चू स्वर्णकाकः अत्र। अस्तु, तर्हि अत्र कीदृशी स्थाने केवलं परिवर्तनं भविष्यति। कीदृशः स्थाने किं भविष्यति? पश्यतु। स्वर्णपक्षः रजतचञ्चू। स्वर्णकाकः।
अर्थात पूर्णम तो एवमेव भविष्यति केवलं कीदृशः स्थाने स्वर्णपक्षा रजत चंचु स्वर्णकाकः भविष्यति। तत्पश्चात् अस्ति निर्धनायाः दुहिता मंजूषायां कानि अपश्यत्। अर्थात निर्धनायाः या दुहिता आसीत् या पुत्री आसीत् सा मंजूषायां कानि अपश्यत्। अत्रैव अस्ति यदा सा मंजूषा समुद्घाटिता अर्थात मंजूषाम् उद्घाटितवती तदा तस्याम् अर्थात मंजूषायां महारहानि हीरकानि दृष्टवती। किं दृष्टवती? महारकानि हीरकानि, महारहानि हीरकानि अर्थात बहुमूल्य हीरे। अत्र पश्यतु, अत्र निर्धनाया दुहिताया मंजूषायां कानि अपश्यत्। कानि स्थाने किं भविष्यति? महारहानि महारहानि हीरकानि। अस्तु, तत्पश्चात् पश्यतु किमस्ति। बालिका किं दृष्ट्वा आश्चर्यचकिता जाता। अर्थात बालिका किं दृष्ट्वा आश्चर्यचकिता जाता। पश्यतु, अत्र अस्ति अस्य उत्तरं। बालिका वृक्षस्योपरि विलोक्य सा च आश्चर्यचकिता सञ्जाता यत् तत्र स्वर्णमयः प्रसादो वर्तते। अर्थात अस्य अर्थं भविष्यति यत् वृक्षस्य उपरि स्वर्णमयः प्रसादं दृष्ट्वा विलोक्य सा आश्चर्यचकिता सञ्जाता। अर्थात किं दृष्ट्वा? स्वर्णमयः प्रसादो। अर्थात अस्य उत्तरः भविष्यति स्वर्णमयः प्रसादो। अस्तु, अत्र किं स्थाने भविष्यति? किम् इति स्थाने किं भविष्यति? स्वर्णमयः प्रसादः। स्वर्णमयः प्रसादः। अस्तु, अर्थात अस्य उत्तरं भविष्यति बालिका स्वर्णमयः प्रसादः दृष्ट्वा स्वर्णमयं प्रसादं दृष्ट्वा स्वर्णमयं भविष्यति। पश्यतु, अत्र अनुस्वारं भविष्यति न तु विसर्ग। स्वर्णमयं प्रसादम्। अस्तु, गर्भिता बालिका कीदृशं सोपानम् अयाचत कीदृशं च प्राप्नोत। अर्थात गर्भिता जा बालिका आसीत् सा कीदृशं सोपानम् अयाचत। अर्थात उसने कैसा सीढ़ी मांगा और कैसा पाया। अत्र पश्यतु, गर्भिता बालिकया प्रोक्तं यत् स्वर्णमयं सोपानेन अहम आगच्छामि। अर्थात उसने तो मांगा सोने का, लेकिन परम स्वर्ण का तत्कृति ताम्रमयम सोपानम प्रायच्छत। उसके लिए तांबे का सोपान उतारा। तो यहाँ पे है कीदृशम, तो कीदृशम जो पहला है उसके जगह पे लिखेंगे हम। अर्थात प्रथमम कीदृशम इति स्थाने भविष्यति
स्वर्णमयम्। अस्तु। तथा च द्वितीयं कीदृशं स्थाने किं भविष्यति? द्वितीयं कीदृशं जास्ति तत्र भविष्यति ताम्रमयम्। अस्तु। तत्पश्चात् अस्ति अधोलिखितानां शब्दानां विलोमपदं पाठात् चित्वा लिखत। पश्चात् इत्यस्य अर्थं भवति यत् अनन्तरं बाद में। तर्हि अस्य विलोमपदं किं भविष्यति? पूर्वम्, अर्थात् पाठे अपि पूर्वम् अस्ति। तर्हि अस्य स्थाने किं भविष्यति? प्रथमस्य उत्तरं पूर्वम्। अस्तु। तत्पश्चात् अस्ति हसितुम्। हसितुम् अर्थात् हस धातु तुमुन् प्रत्यय, हंसने के लिए। तर्हि अस्य उत्तरं किं भविष्यति? विलोमपदं रोदितुम्, अर्थात् रुद् धातु तुमुन् प्रत्यय, रोने के लिए, हंसना रोना। तर्हि अत्र किं भविष्यति पर्यायः? रोदितुम्। पाठे अपि अस्ति रोदितुम्। अस्ति वाक्यं बालिका रोदितुम् आरब्धा। अस्तु। अधः अर्थात् नीचे। तर्हि अधः इत्यस्य विलोमः किं भविष्यति? उपरि। वृक्षस्य उपरि अस्ति वाक्यं, वृक्षस्य उपरि विलोक्य सा आश्चर्यचकिता जाता। तर्हि अस्य उत्तरं किं भविष्यति? उपरि। अस्तु। तत्पश्चात् अस्ति श्वेत। श्वेत अर्थात उजला। उजला का उल्टा क्या हो सकता है? श्वेत इत्यस्य विलोमः किं भवितुमर्हति? कृष्ण अर्थात काला। और भीष्णः कृष्णः आसीत् विलोकितः, वहाँ वाक्य में भी है कि उसने भयानक काला सांप देखा। तो यहाँ विलोम क्या हो जाएगा? कृष्ण। अस्तु। तत्पश्चात् अस्ति सूर्यास्त अर्थात सूर्यास्त। सूर्यास्त कदा भवति? सायंकाले। अर्थात् सायंकाले इत्यस्य विलोमः किं भविष्यति? प्रातःकाले, यदा सूर्यस्य अस्तम् इति सूर्यास्तम्, अर्थात् सूर्य का अस्त होना। तर्हि विलोमः तस्य किं भविष्यति? सूर्यस्य उदयः, अर्थात् सूर्योदयः। पाठे अपि अस्ति सूर्योदयः, अर्थात् अत्र अस्य उत्तरं भविष्यति सूर्योदयः। सुप्त अर्थात निद्रावस्थायां, तस्य विलोमः किं भविष्यति? जाग्रत। परन्तु पाठे तु जाग्रत नास्ति, तर्हि किं भविष्यति? सुप्त इत्यस्य पश्यतु अत्र अस्ति प्रबुद्ध। वाक्ये अस्ति काकः शयित्वा प्रबुद्ध, अर्थात शयनं कृत्वा उत्तिष्ठति अस्ति, जागृति। तर्हि सुप्त इत्यस्य विलोमः किं भवितुम् अर्हति? प्रबुद्धः। अस्तु। तत्पश्चात् अस्ति संधि। संधि भवान् जानाति यत् नि घन अवसत् अत्र अस्ति, अर्थात् नि यदा इकारस्य अग्रे अकारः भविष्यति तर्हि इ स्थाने यो आगच्छति।
यदा इ स्थाने यो आगमिष्यति तदा किं भविष्यति? नि स्थाने य, अर्थात तत्पश्चात अ इत्यस्य अकारः अवसत् इत्यस्य अकारः न्य इत्यस्य यकारे मध्ये आगमिष्यति, अर्थात नी के कार का यो हुआ है, यो हलंत है, और अवसत का जो अकार है वो य में मिल जाता है, क्या बनाएगा? न्यावसत। तत्पश्चात अस्ति सूर्य उदय, अर्थात सूर्य से उदय। पश्यतु, सूर्य उदय अस्ति, यदा अकारस्य अग्रे उकारः भविष्यति तदा किं भविष्यति? अ उ इत्ययोः मेलनयोः ओकारः भविष्यति, अर्थात अ और उ मिलके ओ हो जाता है, तर्हि किं भविष्यति? सूर्योदयः। अस्तु, अग्रे अस्ति वृक्षस्य उपरि, अत्र अपि एवमेव अस्ति, अकारस्य अग्रे उकारः अस्ति, तर्हि किं भविष्यति? वृक्षस्य उकारस्य स्थाने उकारः भविष्यति, अग्रे परि। हि अकार्यत्। अत्र पश्यतु, अत्र अपि इकारस्य अग्रे किम् अस्ति? अकारः, अर्थात इ स्थाने यो आगमिष्यति, तर्हि किं भविष्यति? या अस्तु, अग्रे पश्यतु किम् अस्ति? च एकाकिनी, अर्थात अकारस्य अग्रे एकारः अस्ति, अस्मिन् स्थित्यां किं भविष्यति? अस्यां स्थित्यां अ ए इत्ययोः मेलनयोः ऐकारः भविष्यति, अर्थात किं भविष्यति? चैकाकिनी। चैकाकिनी। अस्तु, अग्रे पश्यतु, इति उक्त्वा, पूर्वमेव वयं पठामः यत् इकारस्य अग्रे यदि गुण भवति, अर्थात कोऽपि अच् भवति, कोऽपि स्वरः भवति, भिन्न स्वरः, तदा इकारस्य स्थाने एकारः भविष्यति, तर्हि किं भविष्यति? इति उक्त्वा। अर्थात इकारस्य स्थाने यकारः आगमिष्यति, उकारः यकारे यकारात् संयोगः भविष्यति उकारस्य, इति उक्त्वा। अस्तु, अग्रे गच्छामः। प्रति अवदत्, अर्थात इकारस्य स्थाने अत्र अपि यकारः एव भविष्यति, एवमेव। प्रत्यवदत्। अस्तु, अग्रे अस्ति प्र उक्तम्, अर्थात अकारस्य अग्रे उकारः अस्ति, पूर्वमेव आसीत्, अर्थात अस्मिन् स्थाने किं भविष्यति? प्रोक्तम्। तत्र एव, अत्र किं भविष्यति? अकारस्य अग्रे एकारः अस्ति, अर्थात एकारस्य स्थाने ऐकारः भविष्यति, तत्रैव। पश्यतु, अग्रे अस्ति तत्र उपस्थिता, अर्थात अकारस्य अग्रे उकारः अस्ति, अर्थात तत्र किं भविष्यति? तत्रो उपस्थिता।
अस्तु। यथा इच्छम् अत्र किमस्ति अकारस्य अग्रे एकारः अस्ति एवं इति स्थित्यां आ इ इत्ययोः स्थानयोः एकारः आगमिष्यति। अर्थात् किं भविष्यति यथेच्छम्। अस्तु अग्रे अस्ति स्थूलपदानि अधिकृत्य प्रश्ननिर्माणं कुरुत। अर्थात ग्रामे निर्धना स्त्री अवसत्। अर्थात अस्माकम् उत्तरं किम् अस्ति निर्धना स्त्री। तर्हि प्रश्नं किं भविष्यति कीदृशी स्त्री। अर्थात निर्धना स्थाने किं भविष्यति कीदृशी। अर्थात अस्य स्थाने प्रश्नं किं भविष्यति कीदृशी स्त्री। तत्पश्चात् पश्यतु किम् अस्ति स्वर्णकाकं निवारयन्ती बालिका प्रार्थयत्। अर्थात स्वर्णकाकं निवारयन्ति। अत्र किम् अस्ति स्वर्णकाकम्। अर्थात अस्माकम् उत्तरम् अस्ति स्वर्णकाकं सुनहरे कौवे को हटाते हुए। तर्हि प्रश्न किं भवितुमर्हति कं निवारयन्ति अर्थात किसको हटाते हुए। तर्हि स्वर्णकाक इत्यस्य स्थाने स्वर्णकाकम् इत्यस्य स्थाने किं भविष्यति कम्। अस्तु सूर्योदयात् पूर्वमेव बालिका तत्र उपस्थिता। सूर्योदयात् अर्थात अत्र उत्तरं कस्मिन् विभक्त्याम् अस्ति कस्मिन् विभक्तौ अस्ति पंचमी। अर्थात अस्य उत्तरम् अपि पंचमी विभक्तौ एव भविष्यति। अर्थात किं भविष्यति कस्मात्। अस्तु अग्रे पश्यतु बालिका निर्धनमातु दुहिता आसीत्। अत्र अपि तत्रैव तथा एव भविष्यति। निर्धना मातु अस्ति अस्य उत्तरं भविष्यति कीदृशी मातु। अग्रे पश्यतु लुब्धा वृद्धा स्वर्णकाकस्य रहस्यम् अभिज्ञातवती। तर्हि प्रश्न उत्तरम् अस्ति स्वर्णकाकस्य अर्थात सुनहरे कौवे का। अस्य उत्तरं किं भवितुमर्हति कस्य अर्थात किसका। बी लोकड़ी ल्यप। ल्यप प्रत्यय किं भविष्यति अन्ते आगमिष्यति और लोकड़ी अस्ति अर्थात बी उपसर्गात् पूर्वं लोकड़ी धातु ल्यप प्रत्ययः अस्ति। तर्हि बी उपसर्ग अस्ति तर्हि बी स्थाने बी एव आगमिष्यति बी। तत्पश्चात् लोकड़ी धातु अस्ति अर्थात लोकड़ी धातु इत्यस्य स्थाने लोक अर्थात अर्धक। तत्पश्चात् ल्यप प्रत्ययस्य यकारः अर्थात शब्दं भविष्यति विलोक्य। निक्षिप्य अर्थात निक्षिप्य इत्यस्य किं भविष्यति नि स्थाने नि छिप। छिप इत्यस्य छिप और ल्यप प्रत्ययस्य यकारः निक्षिप्य। आगम ल्यप अर्थात अत्र किं भविष्यति आ इत्युक्ते आ गम अर्थात गत आगम्य आगत्य उभौ भवितुमर्हति। तत्पश्चात् पश्यतु दृश् कत्वा। कत्वा इत्यस्य प्रत्यये किं भविष्यति त्वा अन्ते आगमिष्यति त्वा अर्थात अत्र भविष्यति दृष्ट्वा।
अस्तु अग्रे सीकत्वा अत्र किं भविष्यति त्वा तु अग्रे आगमिष्यति एव सयित्वा लघुत्तमप् तत् लघु स्थाने लघु एव भविष्यति तमप् प्रत्ययः अस्ति अर्थात् अत्र तमः अत्र विसर्गस्य स्थाने म आगमिष्यति लघुत्तमं यतोहि विसर्गः तु पुल्लिङ्गे भविष्यति। पश्यतु अग्रे अस्ति रोदितुं किम् अस्ति अन्ते तुम् अस्ति अर्थात् अत्र प्रत्ययः किं भविष्यति तुमुन् यदि अत्र प्रत्ययः तुमुन् भविष्यति तर्हि धातुः किं भवितुम् अर्हति रुद् अस्तु दृष्ट्वा अत्रैव अस्ति दृश्कत्वा भवन्तः अपि द्रष्टुं शक्नुवन्ति विलोक्य ल्यप् तत्पश्चात् अस्ति निक्षिप्य अर्थात् निक्षिप्यप् आगत्य आगम्यप् सीकत्वा सयित्वा लघुत्तमम् एवमेव भविष्यति। अत्र अस्ति पूर्वं प्रातरासः क्रियतां कः उक्तवान् कम् उक्तवान् स्वर्णकाकः सर्वदा जः वदिष्यति तस्मिन् मध्ये प्रथमा विभक्ति भविष्यति जं वदति तं मध्ये द्वितीया विभक्ति अर्थात् काम् उक्तवान् बालिकाम् अस्तु तत्पश्चात् अस्ति सूर्यातपे तण्डुलान् खगेभ्यो रक्ष कः उक्तवान् माता कां पुत्रीम् अर्थात् बालिकां पश्यतु तत्पश्चात् अस्ति तण्डुलान् मा भक्ष का उक्तवती बालिका उक्तवती यदा काकः खादति स्म यदा काकः तण्डुलान् खादनासीत् तदा बालिका उक्तवती यत् तण्डुलान् मा भक्ष्य काम् उक्तवती तर्हि कम् उक्तवती स्वर्णकाकम् उक्तवती स्वर्णकाकम् सर्वदा द्वितीया विभक्ति भविष्यति। अस्तु तत्पश्चात् अस्ति अहं तुभ्यं तण्डुलमूल्यं दास्यामि अर्थात् तुभ्यं तण्डुलमूल्यं दास्यति कः उक्तवान् काकः कम् उक्तवान् बालिकाम् अस्तु नीचे अस्ति भो नीचकाक अहम आगता मह्यम तण्डुलमूल्यं पर्यच्छ अर्थात मैं आ गई तुम मेरे चावल के मूल्य दो। भो नीचकाक नीचा का हुआ किसने कहा था लुब्धा बालिका अर्थात गर्विता बालिका। काम उक्तवती स्वर्णकाकम् उक्तवती
पश्यतु। अथा एव प्रश्नानाम् उत्तराणि दत्तानि। तत्पश्चात् अस्ति उदाहरणम् अनुसृत्य कोष्ठकगतेषु पञ्चमी विभक्ते प्रयोगं कृत्वा रिक्तस्थानानि पूरयतु। पश्यतु, अकारान्त शब्द अस्ति, अर्थात् पञ्चमी विभक्तौ किं भविष्यति, आत् भविष्यति। आत् युज्य पञ्चमी विभक्ते निर्माणं कर्तुं शक्नुमः। तर्हि किं भविष्यति, बील्, तत्र बिलात् अस्ति, ग्राम, ग्रामात्, ग्रामाद्, ग्रामात्, ग्रामात् उभौ लिखितुं शक्नुमः। तत्पश्चात् अस्ति पर्वत, अर्थात् केवलम् आद् एव योजनीयं, पर्वताद्। तत्पश्चात् अस्ति वृक्ष, तर्हि किं भविष्यति, वृक्षात् या वृक्षात्, केवलम् आद् एव योजयतु, वृक्षात्। बालकः कस्मात् बिभेति, सिंहात्। अस्तु, तत्पश्चात् अस्ति ईश्वरः त्रायते, कस्मात्, क्लेशात्। अर्थात् अकारान्त ये शब्दाः सन्ति तेषां पञ्चमी विभक्तेः एकवचने आत् योज्य, आद् योज्य, आद् च योज्य पञ्चमी शब्दस्य निर्माणं कर्तुं शक्नुमः। पापस्ति, अर्थात् पापात्। पश्यतु, जना ग्रामाद् बहिः आगच्छति, नद्या पर्वताद् निस्सरति, पर्वतात् अपि लेखितुं शक्नुमः वयम् अत्र, चिन्ता मास्तु, अत्र त अपि लेखितुं शक्नुमः, पर्वतात्, पर्वताद्। अस्तु, एवमेव अद्यस्य कक्षायाः विरामः भविष्यति। नमो नमः।